कार्यं भवति न, तत्र दोषाः समस्याः आगच्छन्ति एव। चलन्तु, चिन्ता मास्तु। तर्हि प्रातिपदिकं वयं पठितवन्तः। प्रातिपदिक नाम किं? प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यनेन सूत्रेण प्रातिपदिकार्थस्य तत्र प्रथमायां भवति, किन्तु प्रातिपदिकं भवति अधातुः अप्रत्ययः। यत्र धातुः न भवति अप्रत्ययः भवति तथा अर्थवत् भवति, अर्थवान् भवति, तद् भवति प्रातिपदिकम्। तु विभक्तिः एकवचनं द्विवचनं बहुवचनं च अत्र सप्त विभक्तयः सप्त जानन्ति एव। प्रथमायामेव सम्बोधनस्य ग्रहणं भवति, तत्र भवति सम्बोधने च इति सूत्रेण। तर्हि अकारान्त नपुंसकलिङ्गशब्दं पदम् अत्र अस्ति फलं। प्रातिपदिकं पश्यामश्चेत् फल इति। तु फलम् इति पदस्य अथवा शब्दस्य अत्र रूपाणि दत्तानि सन्ति। कश्चित् एकः अत्र उच्चारणं कुर्यात्। कः कर्तुम् इच्छति? हस्तं स्थापयेत्। पूर्वं शिक्षानायक। फल शब्द रूप। फलम फले फलानि, फलम फले फलानि, फलीन फलाभ्यां फलहि, फलाय फलाभ्यां फलेभ्यः, फलात् फलाभ्यां फलेभ्यः, फलस्य फलयोः फलानां, फले फलयोः फलेषु, हे फल हे फले हे फलानि। सम्यक्, शोभनम्, उत्तमम्। पार्वती महोदया। फलं फले फलानि, फलं फले फलानि, फलेन फलाभ्यां फलैः, फलाय फलाभ्यां फलेभ्यः, फलात् फलाभ्यां फलेभ्यः, फलस्य फलयोः फलानां, फले फलयोः फलेषु, हे फल हे फले हे फलानि। प्रिया महोदया अत्र पठिष्यति। चिन्तयन्तु, अत्र अस्ति शाकं। शाकं शाके शाकानि, शाकं शाके शाकानि, शाकेन शाकाभ्यां शाकैः, शाकाय शाकाभ्यां शाकेभ्यः, शाकात् शाकाभ्यां शाकेभ्यः, शाकस्य शाकयोः शाकानां, शाके शाकयोः शाकेषु, हे शाक हे शाके हे शाकानि। समीचीनं। चलन्तु अग्रे चलामः। यतोहि अत्रैव अधिकः समयः भवति चेत् अन्यथा सीमा महोदया एकवारं भवती अपि पठतु। भवती पठतु सङ्गणकम्। पठितुम् इच्छति? अन्यथा अग्रे चलामः। संगणकम नहीं पढ़ पाऊंगी अभी। अस्तु, अभ्यासं करोतु तर्हि। तदर्थमेव अत्र तदेव पदं भविष्यति, स एव शब्दः चेत् द्रष्टुं वक्तुं शक्नुवन्ति न। अतः भिन्नपदस्य वयम् अभ्यासं कुर्मः। अत्र लिखितमस्ति, केवलं किञ्चित् तत्र अस्माकम् अवधेयः स्यात्, अधिकं ध्यानं न दातव्यं, किञ्चिदेव। शशाङ्क महोदय। अहं वदामि महोदय? न, अहं वदामि न, भवती यः कश्चिदपि वक्तुम् इच्छति हस्तम् उत्थापयेत्, तस्य नाम अहं स्वीकरिष्यामि। अहं वदामि चेत् कथं ज्ञानं भवति? कः वक्तुम् इच्छति? हस्तम् उत्थापयतु। संगणकं संगणके संगणकानि, संगणकं संगणके संगणकानि, संगणकेन संगणकेन संगणकाभ्यां संगणकैः, संगणकाय संगणकाभ्यां
गणकेभ्यः संगणकानात् संगणकात् संगणकाभ्यां संगणकेभ्यः संगणकस्य गणकयो न संगणकस्य नकारः अट्कुप्यां नुम्बयपि न इत्यादीनि सूत्राणि तत्र भवन्ति। यत्र नकारस्य स्थाने टकारः इति वदति। तर्हि संगणकस्य न संगणकस्य संगणकयोः संगणकानां संगणके संगणकयोः यानी संगणकयो संगणकेषु हे संगणकं हे संगणके हे संगणकानि। अस्तु महोदय, धन्यवादः। अस्तु, नमो नमः। चलामः अग्रे। मेघः बालिका। मेघः बालिका। बालिका पश्यति। बालिका किं करोति? बालिका पश्यति। बालिका पश्यति। बालिका कं पश्यति? मेघः मेघम्। बालिका मेघं पश्यति। मेघः मेघम्। बालिका पश्यति। बालिका मेघं पश्यति। बालकः खादति। बालकः किं करोति? बालकः खादति। सम्यक्। सेवफलम्। बालकः सेवफलं खादति। बालकः किं खादति? सम्यक् श्रवणम्। भारतदेशः। भारतदेशः सैनिकः। सैनिकः रक्षति। सैनिकः किं करोति? सैनिकः रक्षति। सैनिकः भारतदेशः भारतदेशं। सैनिकः भारतदेशं रक्षति। सैनिकः कं रक्षति? सैनिकः भारतदेशं रक्षति। सम्यक्। इदानीं द्वितीया विभक्त्यां तत्र वयं प्रयोगं कृत्वा एकवारं पश्यामः। यथा पाठः पाठं पाठं, श्लोकः श्लोकं मन्त्रः मन्त्रं ग्रन्थः ग्रन्थं विषयः विषयं विषयं ग्रामः ग्रामम् आपणः प्रकोष्ठः प्रकोष्ठं देवालयः देवालयं वित्तकोशः। वित्तकोशं वित्तकोशम्। इदानीं भवन्तः एतानि पदानि सन्ति न, एतानि पदानि उपयुज्य एकम् एकं वाक्यं वदन्तु अथवा नवीनानि अन्यानि अपि पदानि योजयित्वा भवन्तः वक्तुं शक्नुवन्ति। यथा बालकः पाठं पठति अथवा शिक्षकः पाठं पाठयति न, सोहनः ग्रामं गच्छति। एवमेव। अहं संस्कृतविषयं पठामि। भवत्याः नाम स्वीकृतवान् अहम्। सामूहिकं नास्ति चेत् अत्र भवन्तः स्वप्रतिभा प्रदर्शनं न कुर्वन्तु। पूर्वं हस्तम् उत्थापयन्तु, अनन्तरं
न अन्यथा अन्यस्याः अथवा अन्येषां नाम अन्येषां प्रशिक्षकाणामपि कक्षा चलति, तत्र गन्तुं शक्नुवन्ति। अत्र आगच्छन्ति चेत् अनुशासनपूर्वकं पठन्तु। अधुना वदतु अञ्जलि महोदय। ये केऽपि अत्र अनुशासनं पूर्वकं पठितुम् इच्छन्ति ते एव अत्र भवन्तु, अन्यथा आदिनं अहं विज्ञान विषयं पठामि। अस्तु समीचीनम्। अत्र ये केऽपि अत्र पठितुम् इच्छन्ति मम कक्षायां ते अनुशासनपूर्वकं पठन्तु। अनुशासनहीनता मह्यं न रोचते, अतः अत्र पठितुम् इच्छन्ति चेत् अनुशासनम् आवश्यकम्, अन्यथा मास्तु। अन्येषां प्रशिक्षकाणां कक्षायां गच्छन्तु सहर्षं, न अन्यथा अहं स्वयमेव ब्लॉक कृत्वा इतः बहिः करिष्यामि। एतस्य अपेक्षा अनुशासनपूर्वकं न पठन्ति चेत् भवन्तः नाम तत्र अपमाननम् अनुभविष्यन्ति। अतः यः कोऽपि वदति पूर्वं हस्तम् उत्थापयेत्, यत्किमपि वक्तुम् इच्छन्ति। अत्र कश्चिदपि विशिष्टः नास्ति। केचन पुरातनाः सन्ति, तदर्थं तेन साकं सर्वप्रथममेव तदर्थं पृच्छामि, यतोहि ते पठितवन्तः पूर्वम्, अतः त्रुटिपूर्णं न वदिष्यन्ति। अनन्तरं वारं वारं ते हस्तम् उत्थापयन्ति, तथापि अहं तेषां नाम न स्वीकरोमि। किमर्थं? यतोहि नवीनानाम् अपि अभ्यासः स्यात्। यः पठितवान् सः पुनः नाम अभ्यासं कुर्यात्, समस्या नास्ति, तस्य कृतेपि अवसरः मेलिष्यति, किन्तु स एव वदिष्यति वारं वारम् इति नास्ति। चलतु हर्षदा महोदय। पाचिका शाकं पाचयति। पाचिका शाकं पाचयति अथवा पचति। पचति। द्वयमपि समीचीनं, समस्या नास्ति। न लता महोदय। सेविका आपणं गत्वा शाकम् आनीतवती। सेविका आपणं गत्वा शाकम् आनीतवती। शशाङ्क महोदय। अहं वित्तकोशं गच्छामि। अस्तु, वित्तकोशं गच्छति। सीमा पटेल महोदय। अहं श्लोकं पठामि। अस्तु, पार्वती महोदय। सर्वेपि सिद्धाः भवन्तु, कस्यापि नाम स्वीकर्तुं शक्नोमि अहम्। अहं ग्रन्थं पठामि। रीता सिंह महोदय। अहं यानम् आपणं गच्छामि। यानम् आपणं गच्छामि। आं महोदय। पुनः वाक्यं वदतु। अहं यानं गच्छामि। यानं न गच्छामि, अहं यानेन गच्छामि। न, अहं यानेन विद्यालयं गच्छामि। शिक्षा नायक। क्षम्यतां महोदय। अहं पितरं प्रति प्रश्नं पृच्छामि। अत्र क्षम्यतां मध्ये आवश्यकता नास्ति, यतोहि इदानीं पाठयन् अस्मि। त्रुटिः अथवा त्रुटयः तु भविष्यन्ति एव, न, अतः क्षम्यताम् इत्यस्य अत्र स्थानं नास्ति। केवलम् अभ्यासं कुर्वन्तु, वदन्तु। चारुलता महोदय। शिक्षकः प्रश्नं पृच्छति, छात्राः उत्तरं ददति। सम्यक्, उत्तमः अभ्यासः। धापू चौधरी। अहं पूजार्थं देवालयं गच्छामि। अस्तु, गच्छतु, करोतु पूजा। अंशिका तिवारी महोदय। अहं संस्कृतविषयं पठामि। अस्तु, अनुष्ठा वर्मा। अहं ग्रन्थं पठामि। हो गया है, ग्रंथ पढ़ लिए हैं लोग। दूसरा पद। अहं विद्यालयं गच्छामि पठामि। विद्यालयं गच्छामि पठामि। चापि योजयतु न।
तं चां महोदय वदति अथवा आं महोदय भवत्या तु ध्वनिः एव स्पष्टा न भवति। अरुण महोदय। भवतः कक्षायाः परम् अहं पञ्चाध्यायीं पठिष्यामि। सम्यक्, शोभनम्। अन्यः कः विशिष्टः? इन्दिरा महोदया। महोदय, वाल्मीकि महर्षि श्लोकं रचयति, शिष्यान् ग्रन्थं पठन्ति। शिष्याः ग्रन्थं पठन्ति। वाल्मीकिः ग्रन्थं रचयति। शिष्याः। महोदय, धन्यवादः। मयूरी पाटिल महोदया। प्रश्नं किं पृच्छसि महोदय, आदरं किं न पृच्छसि? अस्तु, भवत्याः उत्तरं प्राप्तवान्। मीना महोदया। आं महोदय, मम भगिनी नित्यं मन्त्रपठनस्य अभ्यासं करोति। अस्तु, शोभनम्। प्रिया महोदया। अहं प्रश्नं पृच्छामि, आचार्यः उत्तरं ददाति। रतञ्जा कश्यप महोदय। अत्र भवन्तः वाक्यं न वदिष्यन्ति, वारं वारं वदामि, तर्हि अत्र आगमनस्य आवश्यकता नास्ति। किमर्थम् आगच्छन्ति? तत्र अहं सम्मर्दं न इच्छामि, यावत् भवन्तु तावत् पठन्तु। एकस्य बिन्दोः उपरि यदि चलति वाक्यरचना, तदा तत्र एकं वाक्यं तु निश्चयेन वदन्तु। सेवनाथ ठाकुर महोदय। स्नेहा कुमारी। नमो नमः। अहं मोतिहारी ग्रामं अहं श्रीनाथ ठाकुरः। हरि ओम्। हाँ, यदि कश्चित् वदति तर्हि तन्मध्ये मा पततु महोदय। अन्यः कश्चित् वदति यदा, तावत् तिष्ठतु। स्नेहा महोदया वदतु वाक्यम्। अहं मोतिहारी ग्रामं वसामि। मोतिहारी ग्रामं वसामि, अत्र किं ग्रामे वसामि न, आधारः अस्ति तत्र, अतः मोतिहारी ग्रामे, नगरे, ग्रामे किमर्थं, नगरम् अस्ति, मोतिहारी नगरे वसामि। हाँ, तत्र मोतिहारी नगरं गच्छामि इति समीचीनं न, तत्र द्वितीया भविष्यति। चलतु, सेवनाथ ठाकुर महोदय, इदानीं वदतु भवान्। अहम् इदानीं फलं खादामि। इदानीं फलं खादति। अस्तु, समीचीनम्। सुमित ठाकुर महोदय, म्यूट भवतु महोदय। सुमित ठाकुर, विशु कुमार ज्योतिषी, आनंद कुमारी कैप्टन महोदय अंतिम रूपेण वदिष्यति। जी महोदय। शिक्षिका छात्रान् काव्यशास्त्र विषयं पाठयति। कः वदति? मध्ये कश्चित् वदन् आसीत्। सुमित महोदय वदतु वाक्यम्। अहं ज्ञानेन गृहं गच्छामि। ज्ञानेन न, यानेन। ज्ञानेन महोदय। यानं यानेन, केन यानेन? लोकयानेन, बस् नाम रेल यानेन, वायुयानेन न, तत्र एतदपि योजयितुं शक्नोति। आं महोदय। चलन्तु अग्रे चलामः। अग्रे तृतीया विभक्तेः अभ्यासः। सुधाखण्डः सुधाखण्डेन, अध्यापकः सुधाखण्डेन लिखति। सुधाखण्डः सुधाखण्डेन, सुधाखण्ड इत्युक्ते चौक, अध्यापक चौक से लिखता है, तो सुधाखण्डः सुधाखण्डेन।
दण्डः दण्डेन, वृद्धा दण्डेन चलति। दण्डः अत्र अस्ति न, दण्डेन बहवः वदन्ति दण्डेन, यथा दण्डमण्डितकर इति वदन्ति न, दकारः अस्ति दकारः नास्ति। वृद्धा दण्डेन चलति। न हस्तः हस्तेन, बालिका हस्तेन दर्शयति, अथवा अत्र हस्तमपि दर्शयति इत्यपि भवितुं समीचीनं भवति न। इदानीं वयं तृतीया विभक्तेः परिवर्तनं कृत्वा अत्र वदिष्यामः। यथा नखः, वदन्तु पदस्थले, नखेन। दण्डः, चषकः, चषकेन। आसन्दः, खड्गः, दन्तकुच्चः, स्यूतः, पिञ्जः, शिलाखण्डः, हस्तः, प्रोञ्छः। अत्र पुल्लिङ्गपदानि सन्ति अत्र। तर्हि वयम् एतत् पदम् उपयुज्य एकम् एकं वाक्यं वदिष्यामः। यथा सः चषकेन जलं पिबति, सः हस्ते अथवा अंगुली, तत्र तु न, अंगुली तु स्त्रीलिङ्गे भविष्यति। सः घटेन न जलम् आनयति। कस्मात् आनयति सः विषयः तु भिन्नः भविष्यति न। एवमेव अत्र पदानि दत्तानि सन्ति। एकम् एकं वाक्यं भवन्तः वदन्तु। तर्हि अंजलि महोदय। अहं हस्तेन लिखामि। लिखामि, अहमस्ति चेत् लिखामि, आमि, पठामि, गच्छामि, खादामि, पिबामि इत्यादिकं। लता देसाई महोदय। माता प्रोञ्छेन शिशूना मुखं मार्जयति। सम्यक् अस्ति। आम्। रीता महोदय। मम स्यूते अनेकानि पुस्तकानि स्थापयित्वा अहं विद्यालयं गच्छामि। अस्तु। रीता महोदय। अहं रेलयानेन प्रयागराजं गच्छामि। अस्तु, आगच्छतु। पार्वती महोदय। अहं चषकेन खादामि। चषकेन खादति। चमसेन। अस्तु। अहं चमसेन खादामि। अस्तु। अग्रे अस्ति कः? इदानीं एवमेव दूरवाणी आगच्छति। प्रतिभा महोदय। प्रतिभा महोदय। बालकः चमसेन ओदनं खादति। बालकः चमसेन ओदनं खादति। अस्तु। अग्रे प्रिया महोदय। गायकः कण्ठेन गायति। बालकः कण्ठेन गायति, सुमधुरकण्ठेन। शशाङ्क महोदय। अहं चषकेन जलं पिबामि। अस्तु। हर्षदा महोदय। रामेण सह सीता वनं गच्छति। रामेण सह सीता वनं गच्छति। अस्तु।
रामः रामेण। धापु चौधरी महोदय। कंठेन का वर्गम किम? वयं कंठेन का वर्गम उच्चारणं कुर्मः। कवर्गेन उच्चारयामः। उच्चारणं कुर्मः तदा कवर्गस्य वयं कंठेन कवर्गस्य उच्चारणं कुर्मः अथवा वयं कवर्गम् उच्चारयामः। यतोहि विभज्य प्रयोगः भवति तदा कर्मणि षष्ठी विभक्तेः प्रयोगः। चारुलता महाराणा महोदय। जनाः शिलाखण्डेन गृहं निर्मान्ति। जनाः शिलाखण्डेन गृहं निर्मान्ति। शिक्षा नायक। शिल्पकारः शिलाखण्डेन मूर्तिं निर्माति। आनंद कुमारी कैप्टन महोदय। सः खड्गेन प्रहारं करोति। खड्गेन प्रहारं करोति। स्नेहा कुमारी। अहं मार्गेण लाव पश्यामि। किं पश्यति? बिल्ली को बिलाव बोलते हैं। हाँ, तु मार्गेण न पश्यामि, मार्गे विडालं पश्यामि न। अत्र तृतीया विभक्तिः न भविष्यति। नाम यत्र युक्तता स्यात्, योजनम स्यात्, किसी के साथ जा रहे हैं, सह समम साकम सार्धम योगे तृतीया न, तत्र अथवा तत्र सहायता अथवा केनापि सह संयोगः तथा तत्र स्यात् न। यथा पुस्तकेन पठामि न, तर्हि पुस्तकस्य सहायतां स्वीकृत्य पठति, अतः पुस्तकेन पठामि। फेनकेन स्नानं करोमि, तत्र तु नपुंसकलिङ्गे मन्येव तु, किन्तु तृतीयायां तथैव चलति। तु कथनस्य आशयः यत्र वदति न तत्र सहायता अथवा केनापि सह अपि गच्छति तथापि तु सहायता एव भवति। तु तृतीया विभक्तेः तदा तत्र प्रयोगः स्यात् इति विचार्य न। यथा से हिन्द्यां वदामः चेत् से या के द्वारा, किन्तु से इत्यस्य प्रयोगः तृतीयायामपि भवति पञ्चम्याम् अपि भवति। कथं तत्र भविष्यति निर्णयः? तर्हि पञ्चम्यां पृथक्ता भवति, पृथक्करणं न। यथा गृहात् गच्छति, कुत्र गच्छति? विद्यालयं। सः गृहात् गच्छति अथवा सः विद्यालयं गच्छति। सः इति प्रथमायां, विद्यालयम् इति द्वितीयायां। केन गच्छति? लोकयानेन। सः लोकयानेन विद्यालयं गच्छति। लोकयानेन गच्छति, समीचीनं न। सः मित्राय पुस्तकं दातुं लोकयानेन विद्यालयं गच्छति। कस्मात् गच्छति? सः गृहात् मित्राय पुस्तकं दातुं लोकयानेन गच्छति न। एवमेव तत्र सर्वेषां विभक्तीनां वयं प्रयोगं कर्तुं शक्नुमः एकस्मिन्नेव वाक्ये। एकः श्लोकः अपि अस्मिन्नेव सन्दर्भे अस्ति भगवतः श्रीरामस्य न। रामो राजमणिः सदा विजयताम् इत्यादिकं। चलन्तु अग्रे चलामः। संख्याविशेषणम्। अद्य वयं संख्याविशेषणविषये पठिष्यामः। संख्याविशेषणं नाम किम्? यथा सुधाखण्डः, तर्हि एकः सुधाखण्डः। पत्रिका, एका पत्रिका। लेखनी, एका लेखनी। पुष्पम्, एकं पुष्पम्। अत्र यदस्ति एकः एका एकम् अथवा द्वौ सुधाखण्डौ, द्वे लेखनी, द्वे पत्रिके, द्वे लेखन्यौ, द्वे पत्रिके, एके न क्षम्यताम्, एके वदामि, द्वे पुष्पे। तर्हि अत्र भिन्न संख्या अस्ति न, संख्यायाः बोधः भवति। तस्य विशेषणं यद्भवति वदति विशेष्यः न। तर्हि अत्र विशेष्यस्य विशेषणरूपेण अत्र स्थापितमस्ति न। सुधाखण्डः विशेष्यः। कितने सुधाखण्ड हैं? कति सुधाखण्डाः सन्ति? तर्हि एकः, द्वौ, त्रयः, चत्वारः इत्यादिकम्। तु अत्र
एकः एका किमर्थमस्ति संख्यावाचकमस्ति यत्र अस्ति संख्या अतः संख्यावाचकम् अत्र अस्ति विशेषणरूपेण मन्ये पदम् इतोपि भिन्नरीत्या पश्यामः उत्तमः बालकः यथा अत्र अस्ति उत्तमा बालिका उत्तमं मित्रं तो बालकः बालिका मित्रं त्रिषु लिङ्गेषु अत्र अस्ति विशेष्यः एतेषां पदानाम् अथवा शब्दानां वाक्यानां वा विशेषणं वदति कः वदति यथा पुल्लिङ्गे यल्लिङ्गं यद्वचनं याच विभक्तिः विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य यद्लिङ्गं भवति तदेव लिङ्गं विशेषणस्य अपि भवति यत् यः पुरुषः तदेव विशेषणस्यापि यल्लिङ्गं यद्वचनं भवति तद्वचनमपि विशेषणस्यापि भवति उत्तमः उत्तमा उत्तमम् अत्र बालकः बालिका मित्रं च क्रमशः एतेषां विशेषणरूपेण अत्र स्थापितम् अस्ति गुणं वदति न क्वालिटी न अतः गुणवाचकविशेषणं न उत्तमः बालकः अच्छा बालक है उत्तमा बालिका बढ़िया न उत्तमा बालिका उत्तमं मित्रम् अथवा सुन्दरः बालकः सुन्दरी बालिका सुन्दरं चित्रं न एतत् सर्वं किमस्ति गुणवाचकं गुणं वदति यतः गुणवाचकं तथैव अत्र एकः बालकः एका बालिका एकं मित्रम् अत्र बालकः बालिका मित्रं विशेष्यरूपेण अत्र सन्ति एतेषां विशेषणं किं क्रमशः एकः एका एकं दत्तमस्ति संख्या अस्ति यतः संख्यावाचकं विशेषणं न तर्हि अत्र यथा गुणवाचकविशेषणं भवति तथैव इत्युक्ते कथनस्य आशयः संख्यावाचकं विशेषणम् अपि भवति न इतोपि अपि सर्वनामवाचकं विशेषणं वयं ततः इतः पूर्वमेव पठितवन्तः न यथा उत्तमः बालकः तर्हि सः बालकः उत्तमा बालिका सा बालिका उत्तमं मित्रं तत् मित्रं तत्र किमस्ति सर्वनामवाचकं विशेषणम् अत्र किमस्ति संख्या अस्ति अतः सर्वनामवाचकं विशेषणं तथा सर्वनामविशेषणम् इति वक्तुं शक्नुमः इदानीं क्रमशः एकवचने द्विवचने बहुवचने च चिन्तयिष्यामः वयम् एकसंख्यावाचकं यद् भवति तद् नित्यम् एकवचनान्तं भवति यतोहि एकवचने एव अस्ति तर्हि अत्र तु द्विवचने बहुवचने न भविष्यति एका एव संख्या तर्हि एकवचने एव यतोहि एकवचने किम् एकवचने एक बार ही वचन कहा जाएगा न तर्हि नायकः एकः नायकः शिक्षिका एका शिक्षिका भगिनी एका भगिनी यानम् एकं यानम् अत्र पश्यामश्चेत् पुल्लिङ्गे यः यत्किमपि पदं भवतु नाम नायकः एकः नायकः गायकः एकः गायकः रामः एकः रामः छात्रः एकः छात्रः शिक्षकः एकः शिक्षकः अत्र सर्वत्रापि एकः एव यतोहि एकवचने अत्र अस्ति पुल्लिङ्गे अस्ति यतः पुल्लिङ्गस्य संख्यावाचकं विशेषणम् एकवचनस्य एकः शिक्षिका इदानीम् आकारान्त स्त्रीलिङ्गे ईकारान्त स्त्रीलिङ्गे मध्ये आगच्छामः न अथवा यत्किमपि स्त्रीलिङ्गपदं भवतु तत्र एका एव भवति न अत्र शिक्षिका अस्ति चेत् एका भगिनी अस्ति चेत् एकी इति न भवति न एका एव अतः भवन्तः स्वमनसि धारयन्तु एका शिक्षिका शिक्षिका एका शिक्षिका राधा एका राधा गीता एका गीता मीता एका मीता अंजलि एका अंजलिः न मालती इदानीम् आगच्छामः इकारान्ते स्त्रीलिङ्गे मालती एका मालिती एका एव अत्र मालती अस्ति न मालित्यो मालित्यः तु न सन्ति न एका मालिती भगिनी एका भगिनी शोधनी एका शोधनी बालिका एका बालिका लेखनी एका लेखनी तु अत्र एका अभवत् यानम् एकं यानं पुष्पम् एकं पुष्पं फलम् एकं फलम् अत्र कथनस्य आशयः नित्यरूपेण एकवचने एव भविष्यति न अत्र विशेष्यः यदि एकवचने अस्ति तदा अग्रे अस्ति अग्रजौ द्विवचने किं भवति द्विसंख्यावाचकं यद् भवति विशेषणं तद् नित्यरूपेण द्विवचनान्तं भवति यतोहि विशेष्यः अपि द्विवचने अस्ति अतः द्विवचने एव भविष्यति अतः अस्य न तु एकवचनं भवितुं शक्नोति न तु बहुवचनम् अग्रजौ द्वौ अग्रजौ महिले अत्र अग्रजौ द्वौ अग्रजौ लेखकौ द्वौ लेखकौ गायकौ द्वौ गायकौ अत्र तु समस्या नास्ति मन्ये अवबोधः भवति द्वौ अग्रजौ द्वौ लेखकौ द्वौ गायकौ द्वौ पाठकौ न द्वौ चिन्तकौ
अत्र किञ्चित् अत्रापि तथा समस्या नास्ति। महिला महिला महिले, तर्हि महिले द्वे महिले, छात्रे द्वे छात्रे, लेखिके द्वे लेखिके। किञ्चित् अत्र समस्या भवितुं शक्नोति, यथा सखी सख्यौ, सखी सखी सख्यौ इति द्विवचने। तर्हि द्वे सख्यौ, अत्र भवतां चिन्तनं भवितुं द्वौ इति किमर्थं न, द्वौ सख्यौ न, द्वौ इति पुल्लिङ्गे एव भवति, अत्र न भविष्यति। द्वे सख्यौ, द्वे लेखन्यौ, द्वे पाचन्यौ, द्वे द्वे तत्र घट्यौ न, द्वे दूरवाण्यौ, अत्र इकारान्त स्त्रीलिङ्गे भविष्यति। नपुंसकलिङ्गे अत्र पश्यामः फलं फलं फलेति, द्वे फले, द्वे पुस्तके, द्वे व्यजने, द्वे उपनेत्रे, द्वे द्वारे, द्वे फलके, अत्र सर्वत्रापि द्विवचनान्तम् अस्ति। भवतामपि क्रमः आगमिष्यति, यतोहि शीघ्रं वदामि, अनेन भवन्तः वाक्यानि वदन्तु। अन्तः प्रति स्तरम् अहम् अत्र पाठयिष्यामि चेत् मम कक्षा द्वयमेव पृष्ठे भवति, इतोपि पृष्ठे भविष्यति न, अग्रिममासे पुनः मन्ये भवति तथैव। तो किञ्चित् वयं नाम शीघ्रेण चलामः, क्षम्यतां शीघ्रं चलामः, वेगेन चलामः। सैनिकाः अत्र बहुवचने, बहुवचने आगच्छामः चेत् त्रिसङ्ख्यावाचकं भवति अथवा त्रयाधिका, सर्वत्रापि बहुवचने एव भवति न, अतः सैनिकाः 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 सैनिकाः, त्रयः सैनिकाः, पुल्लिङ्गे त्रयः इति पदं भवति, त्रयः सैनिकाः, बालकाः त्रयः बालकाः, लेखकाः त्रयः लेखकाः, गायकाः त्रयः गायकाः, पाचकाः त्रयः पाचकाः, अभियन्तारः त्रयः अभियन्तारः। स्थालिका, स्थालिका स्थालिके स्थालिकाः, स्थालिकाः तिस्रः स्थालिकाः, तिस्रः पेटिकाः, तिस्रः नाम स्त्रीलिङ्गे अत्र आकारान्ते तिस्रः, ईकारान्तेपि तिस्रः, नाम मुख्यरूपेण आवश्यकं नास्ति यत् केवलम् अकारान्तमेव पदं भवतु न, यथा मुनिः, मुनयः अत्र पदमस्ति, तर्हि इकारान्तं, सर्वत्रापि पुल्लिङ्गे त्रयः एव, स्त्रीलिङ्गे तिस्रः एव, अकारान्तम् आकारान्तम् इकारान्तम् ईकारान्तम् उकारान्तम् उकारान्तं विकारान्तं यत्किमपि पदं भवतु सर्वत्रापि तिस्रः एव, नाम त्रिसङ्ख्यावाचके विशेषणे। तर्हि तिस्रः स्थालिकाः, तिस्रः दर्व्यः, दर्वी दर्व्यौ दर्व्यः, घटी घट्यौ घट्यः, नदी नद्यौ नद्यः इत्यनेन तिस्रः दर्व्यः, तिस्रः घट्यः, तिस्रः लेखन्यः इत्यादिकं। वस्त्राणि, त्रीणि वस्त्राणि, अत्र मन्ये नपुंसकलिङ्गे तथा समस्या न भवति न, अनेन ज्ञानं भवति। वस्त्राणि आणि न, त्रीणि वस्त्राणि, त्रीणि व्यजनानि, त्रीणि सङ्गणकानि, त्रीणि उपनेत्राणि, त्रीणि फलकानि इत्यादिकम्। चतुर्सङ्ख्यावाचकं विशेषणं यद्भवति तत् नित्यं बहुवचनान्तं, यतोहि त्रितः अग्रे सर्वत्रापि बहुवचनान्ते एव भवति, बहुवचने एव भवति। यथा कण्डोलः, तर्हि कण्डोलः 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 कण्डोलाः, चत्वारः कण्डोलाः। कलिका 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 कलिकाः, चतस्रः कलिकाः। अंगुली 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 अंगुल्यः, चतस्रः अंगुल्यः। पुल्लिङ्गे चत्वारः, स्त्रीलिङ्गे चतस्रः, नपुंसकलिङ्गे चत्वारि। भवनानि चत्वारि भवनानि, गृहाणि चत्वारि गृहाणि, वस्त्राणि चत्वारि वस्त्राणि न। अत्र चतुर्सङ्ख्यावाचकं किं भवति, नित्यं बहुवचनान्तं भवति। अत्र एकतः चतुर्वाचकं संख्या भवन्तः चिन्तयितुं शक्नुवन्ति, महोदय केवलं चतुर्वाचकं किमर्थं, किम् अग्रेपि एवं भवति वा, तु न। एकतः चतुर्पर्यन्तमेव तत्र संख्यासु लिंगभेदः भवति। 1 से 4 तक ही तीनों लिंगों में पाए जाते हैं, उसके बाद पंचतः एकस्मिन् लिंगे एव भवति न। पंचतः 9-10 पर्यन्तम् एकस्मिन् लिंगे एव, नाम नपुंसकलिंगे। यदि 29 इति करोति चेत् 29तः 99 पर्यन्तं स्त्रीलिंगे, 100 इति नपुंसकलिंगे न। अनन्तरम् इतोपि अग्रे सहस्रम्, अयुतं, नियुतं, प्रयुतं, लक्ष्यं न इत्यादिकं नपुंसकलिंगे। मध्ये मध्ये कुत्रचित् स्त्रीलिंगे आगच्छति, कुत्रचित् नपुंसकलिंगे, प्रायः अग्रे तु नपुंसकलिंगे अस्ति।
चलन्तु तर्हि एकदा चतुर्वाचकं पर्यन्तं किं संख्यावाचकं विशेषणम् अभवत्। तर्हि एकः इति अस्ति यथा पदम् एकवारं भवन्तः उच्चारयन्तु। अहं ग्रामः वदामि, भवन्तः एकः ग्रामः एवं वदिष्यन्ति न। ग्रामः एकः नाम एक इत्यस्य इदानीम् उच्चारणं स्यात्। ग्रामः एकः ग्रामः छात्रः एकः छात्रः एकः छात्रः लेखकः गायकः पाठकः पाचिका हाँ एका पाचिका वाटिका एका वाटिका लेखिका नगरी दूरवाणी एका दूरवाणी लेखनी वनम एकं वनं पुस्तकम् अस्तु। द्वि इत्यस्य संख्यावाचकं विशेषणं यथा रक्षकः रक्षकः रक्षकौ द्वौ रक्षकौ रक्षकौ छात्रौ शिक्षकौ नायकौ घट्यौ बाबा वदन्ति द्वौ घट्यौ द्वे स्त्रीलिङ्गे द्वे घट्यौ सख्यौ द्वे सख्यौ बालिके मित्रे फले चलन्तु इदानीं क्रमशः अहं नाम त्रिमध्ये त्रयः तिस्रः त्रीणि चतुर्मध्ये अत्र चत्वारः चतस्रः चत्वारि इति भवन्ति न जानन्ति एव। इदानीं भवन्तः एकमेकं केवलम् एकस्य इति वदन्तु न यथा एकः बालकः एका छात्रा एका पुत्री एकं गृहम् अत्र चत्वारि वाक्यानि भविष्यन्ति एक इत्यस्य न। तर्हि लता महोदय आरम्भं करोतु। एकः बालकः एका छात्रा एका पुत्री एकं गृहम्। हाँ भवन्तः अत्र भिन्नपदमपि अग्रे पृष्ठेपि कर्तुं शक्नुवन्ति आवश्यकं नास्ति यद् लिखितमस्ति तदेव पठन्तु न परन्तु केवलम् अभ्यासार्थम्। अंजलि महोदय एकः धावकः एका सेविका एका भगिनी एकं पुस्तकम्। चलतु शशाङ्क महोदय एकः शिक्षकः एका वैद्या एका सखी एकं वनम्। चारुलता महाराणा महोदय एका शिक्षिका एकः कुक्कुरः एकं यानम्। स्त्रीलिङ्गे अस्तु चलतु अग्रे एकस्थाने द्विसङ्ख्यावाचकं विशेषणं वयं पश्यामः। तर्हि शिक्षानायक आरम्भे वदतु। द्वौ श्रमिकौ द्वे महिले द्वे युवत्यौ द्वे उपनेत्रे। सम्यक् भवन्तः किं कुर्वन्तु व्यवसायिकानां नामानि तत्र स्थापयन्तु क्रमशः लिङ्गानुसारं न। नायकः गायकः पाचकः प्रायः आरम्भे स्त्रीलिङ्गे लिखन्तु चेत् एवं स्यात् यत् साक्षात् नायिका न भवेत् न यतोहि नायकः स्मरणे अस्ति चेत् नायिका भविष्यति एव यत्र नाम सन्देहः तस्यैव स्त्रीलिङ्गे लिखन्तु अन्यथा अन्यानि पदानि यथा अत्र चिकित्सकः लिखितवान् स्त्रीलिङ्गे लिखन्तु वैद्य यतोहि चिकित्सिका तत्र स्त्रीलिङ्गे भविष्यति एव न।
तु एवम् एवं पदं तत्र कृत्वा लेखिष्यन्ति चेत् व्यवसायानामपि अभ्यासः, व्यावसायिकानां नामानि अपि स्मरणे भविष्यन्ति, वाक्यमपि सम्यक् वक्तुं शक्नुवन्ति। प्रिया महोदय। द्वौ पाचकौ द्वे अनुवैद्या एका द्वे अनुवैद्या द्वे एका अनुवैद्या। अच्छा, अत्र द्वे द्वि इति संख्यावाचकं विशेषणं। द्वे अनुवैद्यै। द्वे अनुवेद्यै कथं? द्वे यथा छात्रा छात्रे, तर्हि वैद्या वैद्ये। तर्हि द्वे अनुवैद्ये। द्वे अनुवैद्यै। अनुवैद्ये कथं? द्वे अनुवैद्ये, रमा रमे, छात्रा छात्रे, बालिका बालिके, वैद्या वैद्ये, चिकित्सिका चिकित्सिके। आं महोदय, द्वे अनुवैद्ये। एका युवती एकं समपत्नी। अरे अत्र द्वि इति चलति, तर्हि एका युवती किमर्थं? द्वे युवत्यौ, युवती युवत्यौ, द्वे युवत्यौ, द्वे घट्यौ। द्वे युवत्यौ द्वे समपत्रे। द्वे समपत्रे। बहुनामत्र सन्देहः भवति महोदय, अत्र स्त्रीलिङ्गेऽपि द्वे, नपुंसकलिङ्गेऽपि द्वे, कथं ज्ञानं भविष्यति? वाक्यं दृष्ट्वा, तत्र यद् वाक्यं भविष्यति शिष्ये इति लिखितमस्ति, तर्हि रमा रमे इति चिन्तयन्तु, अत्र भविष्यति शस्त्रम्, अत्र शस्त्रे शस्त्रम् इति नपुंसकलिङ्गे। अतः भवतां तत्र निर्धारणं भविष्यति स्वयमेव पदं दृष्ट्वा, स्त्रीलिङ्गे अस्ति अथवा नपुंसकलिङ्गे, तथानुसारं तत्र प्रयोगं कर्तुं शक्नुमः। ऋजीशं मन्ये कस्यचित् आसीत्, किमस्ति? अतः अत्र पानपात्रम् इति लिखितमस्ति। अनुवैद्या इत्युक्ते वैद्यस्य पृष्ठे या धावति न, का भवति? नर्स्। चलन्तु, इदानीं त्रिसङ्ख्यावाचकं विशेषणं वदामः। समयः अधिकः अस्ति, शीघ्रं शीघ्रं एकः द्वौ एव वाक्यं वदिष्यति। इंदिरा कृष्णन् महोदय आरम्भं कुर्यात् त्रि इति संख्यावाचकविशेषणस्य। इंदिरा महोदय। शिक्षा नायक। महोदय। अस्तु, वदतु। गायिका त्रीणि गीतानि। अत्र चत्वारि वाक्यानि भविष्यन्ति। अकारान्त पुल्लिङ्गे, आकारान्त स्त्रीलिङ्गे, ईकारान्त स्त्रीलिङ्गे, नपुंसकलिङ्गे च। चलतु, मन्ये सम्यक् आसीत्, मध्ये किञ्चित् ध्वनिभेदः आसीत्। सुरभि पाण्डे महोदय, भवती अत्र कथां श्रोतुं न आगता, वाक्यं वदतु। तावत् आनन्दकुमारी कैप्टन महोदय उक्तवती वा न? न महोदय। त्रयः वृक्षाः, तिस्रः नायिकाः, तिस्रः लेखन्यः, त्रीणि क्षेत्राणि। सम्यक्, समीचीनम्। इदानीम् अग्रे प्रिया महोदय वदिष्यति, शीघ्रम्। त्रयः कूपः। कूपाः, त्रयः कूपाः। त्रयः कूपाः, तिस्रः कक्षानि। तिस्रः कक्षाः। तिस्रः कक्षाः, त्रीणि गन्त्री। गन्त्री गन्त्र्यौ गन्त्र्यः, मन्त्री मन्त्रीन् इति यथा पदं भवति न, तथैव गन्त्र्यः। त्रयः गन्त्र्यः। तिस्रः गन्त्र्यः, त्रयः न। तिस्रः गन्त्र्यः। गन्त्री अर्थं किम् अस्ति महोदय? कः, कोऽपि जानाति? अत्र बहु संस्कृते किमस्ति, सरलमेव अस्ति।
गम धातुं जानन्ति, किं भवति तत्र? गमनं भवति ना। तो यह गमनं कारयति, ऐसी गाड़ी जो लेके जाए कहीं ना। बैलगाड़ी भवतु अथवा पूर्वम् आरम्भे बैलगाड़ी आसीत् न, तु गन्त्री तदेव तस्मिन् अर्थे एव आसीत्। इदानीं यत् लोकयानं रेलयानं यदस्ति सर्वं गन्त्री एव अस्ति। यानम् इति न योजयतु, गन्त्री स्त्रीलिङ्गे भविष्यति, अन्यत् तु किमपि न भवति न। अन्ये जानन्ति चेत् वदन्तु। हाँ, चलन्तु अग्रे। नपुंसकलिङ्गे वाक्यं वदतु। ध्वनिः न गच्छति किं मम? हाँ, सुरभि महोदया वदतु। महोदय, चतुर्सङ्ख्यावाचकं विशेषणम्। अत्र छुट्टी नास्ति, आगच्छन्ति चेत् वाक्यं वदन्तु। जना चिन्तयन्ति आएंगे खाएंगे, अत्र यथा होटल मध्ये भवति अथवा किं बफा सिस्टम, गच्छन्ति स्वयमेव खादित्वा आगच्छन्ति। पूर्वं भवति यदा उपविश्य खादन्ति स्म जनाः, तदा सर्वैः सह परिचयः भवति। हाँ भैया, केकरे घरे के कहाँ से आया, तस्मिन्नेव अर्थे अस्ति। पृष्टवान् कश्चित् एकः मन्ये यवनयुवकः कस्मिंश्चित् कार्यक्रमे गतवान्, तत्रत्यः यः मुख्यः आसीत् पृष्टवान्, किसके लड़के हो, कस्य पुत्रः? फलाने का। तस्य। अच्छा, पितुः नाम किं? नाम उक्तवान् तदेव अभवत्। पितामहस्य नाम, गोत्रः कः? चलतु, फलाना गोत्रः। तस्मिन् किं न, यथा उक्तवान् तस्मिन् सन्दर्भे अस्ति पाणे इत्यस्य न। कौन पाणे? फलाना उक्तवान्, फलाना पाणे। तो तस्मिन् कः पाण्डेयः अस्ति? तदा सः तस्य मुखात् स्वयमेव उक्तवान्, या अल्लाह पाण्डे मम पाण्डे न। तो तथैव अत्र अस्ति। अत्र कस्मात् उक्तवान् न जाने, किन्तु चलन्तु, जानन्तु कथा इयमस्ति। तो यदस्ति अत्र चतुर्सङ्ख्यावाचकं विशेषणम्। इदानीं हस्तम् उत्थापितवती सुरभि महोदया, मन्ये आगता अस्ति। चलतु, श्रावयतु। चत्वारः सिंहाः, चतस्रः भगिन्यः, चत्वारि मुखानि। ईकारान्ते स्त्रीलिङ्गे कः वदिष्यति? अस्तु, लता महोदया आद्य धापु चौधरी समापनं करिष्यति। लता महोदयायाः परं सिद्धः भवतु। चत्वारः वक्तुं शक्नोति न महोदय? भवती वदिष्यति तदा तु अहं सूचयिष्यामि सम्यक् वा न वा? चत्वारः हनुमन्तः। हाँ, तत्र हनुमत् इति पदं हनुमत् इति प्रातिपदिकं भवति न। हनुमत् पदस्य तत्र किं भवति? किं? चत्वारः हनुमन्तः। हनुमत् इति पदस्य किं भविष्यति? यथा जगत् इति भवति न, तथा तत्र जगत् इति जानन्ति रूपं? जगत् जगति जगन्ति। किन्तु अत्र तथा न भविष्यति। यतोहि तत्र किमस्ति? नपुंसकलिङ्गे न। अत्र हनुमान् किमस्ति? तत्र तकारान्त पुल्लिङ्ग अस्ति। तर्हि यथा राजन् नकारान्त अस्ति न। महान् अस्ति। उपनिषत् स्त्रीलिङ्गे अस्ति। तर्हि चत्वारः हनुमन्तः सम्यक् नास्ति। किं भविष्यति नाम अरुण महोदय? हनुमन्तः सम्यक् नास्ति।
हनुमन्तः भवति। हनुमान् अत्र मतु प्रत्ययः अस्ति न? मतु प्रत्ययः अस्ति, हनुमन्तः भवति महोदय। हनुमान् हनुमन्तौ हनुमतः हनुमन्तः। अनन्तरम् अत्र द्विवचने द्विवचनस्य बहुवचने पंचमी एकवचने षष्ठी एकवचने च हनुमतः इति न। अतः अस्माकं ध्यानं स्यात्, तत्र त्रुटिः न स्यात् न। ज्ञातवती भवती? न महोदय। हनुमान् हनुमन्तौ हनुमन्तः आम्। हनुमतः इति भवति द्वितीया बहुवचने, पंचमी एकवचने, षष्ठी एकवचने च। अच्छा। अब यथा अहं चिन्तयामि तदर्थमेव किमस्ति, नहि सर्वः सर्वं जानाति सर्वज्ञो नास्ति कश्चन, बारं बारं वदामि न। अत्र केवलम् अहं पाठयामि एव न, अत्र भवद्भिः साकं पठामि अपि न। अतः यथा मम स्मरणे आयाति हनुमन्तः एव, किन्तु इतोपि एकवारं दृष्ट्वा कुत्रापि सूचयिष्यामि, अथवा अहं रूपम् अनन्तरं प्रेषयिष्यामि। शीघ्रं वदतु महोदय, समयः अधिकः अभवत्। चतस्रः स्मृतिशलाकाः अधुना चतस्रः कार्यकर्तृः चत्वारि सोपानानि। अस्तु समीचीनम्। अन्ते धापु चौधरी वदिष्यति, अनन्तरम् अद्य शान्तिमन्त्रं भविष्यति, यस्य दायित्वम् आसीत् सः वदेत्। चत्वारः चोरः चौराः चतस्र नायकः चतस्रः नायकाः चतस्र द्रोण्यः चतस्रः द्रोण्यः। अस्तु। चत्वारि वातायनानि चत्वारि वातायनानि। समीचीनम्। तर्हि समापनं कः करिष्यति अद्य शान्तिमन्त्रम् उक्त्वा? अनुष्ठा वर्मा कुत्र अस्ति? वाक्यं वक्तुं न आगच्छति, अनन्तरं वदति महोदय हमारा शांति मंत्र कब होगा, महोदय अपि न वदति। सर जी कस्मात् ध्वनिः आगच्छति? शिवनाथ ठाकुर महोदय म्यूट भवतु। अनुष्ठा वर्मा नास्ति, तर्हि अन्यः कश्चित् वदेत् न। कः वदिष्यति? अद्य मालती महोदय। मालती महोदय किं मम ध्वनिः न आगच्छति? ध्वनिः आगच्छति महोदय जी। हाँ तो महोदय जी कब वदिष्यति? महोदय शांति पाठ करना है। ना ना, प्रतिदिनं मैसेज करोति भवती, संदेशं प्रेषयति महोदय जी मम शांति मंत्रं कदा भविष्यति? ध्यानमत्र न भवति किम्? चलतु सुरभि महोदय भवती कारयतु शांति मंत्रम्। जी महोदय। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु